वराहपुराणम् त्रयोविंशत्यधिकशततमोऽध्यायः अत सुमनो गन्धादिमाहात्म्यम् आर्तिकशुद्धद्वादश्याम् प्रबोधिनी कर्म शैशिरं कर्म द्वादशे माहात्म्यम् हरये गन्धपत्र समर्पणम्। सुत उवाच श्रुत्वा तु कोका माहात्म्यम् पृथिवी धर्म संहितम् विस्मयम् परमं याता श्रुत्वा धर्मं महौजसम्। धरण्युवाच अहो प्रभाव कोकाया माहात्म्यं क्रोढरूपिणः तिर्यज्ञोणी गतो वापि प्राप्तो यत्परमां गतिम्। तव देव प्रसादेन किञ्चिद् इच्छामि वेदितुम् यन्मया पूर्व पृष्टोऽसि केन धर्मेण मानवाः तपसा कर्मणा वापि पश्यन्ति त्वां हि माधव प्रसाद सुमुखो भूत्वा निखिलं वक्तुमर्हसि। एवं पृष्टस्तदा देव्या माधव्या स तु माधवः प्रहस्य पुनरेवेदं वक्तुं समुपचक्रमे। श्रीवराह उवाच एवमेतन्महाभागे यथा त्वं भीरो भाषसे कथयिष्यामि ते धर्मम् गोह्यं संसार मोक्षणम् गते मेघागमे काले प्रसन्न शरदाशये अम्बरे विमले जाते विमले शशिमण्डले नातिशीतं न चात्युष्णे काले हंस विराविणी कुमुदोत्पलकह्लाद कुमुदोत्पलहह्लार पद्म सौरभ निर्भरे कुमुदस्य च मासस्य भवेद्या द्वादशी शुभा तस्या मामर्चयेत्यस्तु तत्प्रभावं शृणुष्व मे। यावल्लोकाश्च धार्यन्ते तावत्कालं वसुन्धरे मद्भक्तो जायते धन्यो नान्यभक्तः कदाचन। कृत्वा ममैव कार्याणि द्वादश्यां तत्र माधवी ममैवाराधनार्थाय इमं मन्त्रमुदीरयेत्। मन्त्रः ब्रह्मणा च रुद्रेण यस्तूयमाना भवान् ऋषे वन्दितो वन्दनीयश्च प्राप्ता द्वादशीयं ते प्रबुद्ध्यस्व चाग्रश्वमेधागता पूर्णश्चन्द्र शारदाणि पुष्पाणि लोकनाथ तुभ्यमहं ददानीति धर्महेतोस्तव प्रीतये प्रबुद्धं जाग्रतम् लोकनाथ त्वां भजमाना यज्ञेन यजन्ते सत्रेण सत्रिणो वेदैः पठन्ते भगवन्त
शुद्धा प्रबुद्धा जाग्रतो लोकनाथ। एवं कर्माणि कुर्वन्ति द्वादश्यां वै यशस्विनी मम भक्ता व्रतं श्रेष्ठं ते यान्ते परमां गतिम्। एवं वै शारदं कर्म निखिलं कथितं मया देवि त्वं सारमोक्षार्थं मम भक्त सुखावहम्। इति प्रबोधिनी कर्म अन्यच्च ते प्रवक्ष्यामि शैशिरं कर्म शोभनम्। यानि कर्माणि कुर्वन्ति पुंसो यान्ति परां गतिम्। शेतवाताभि संतप्ता मम भक्त्या व्यवस्थिताः अनन्यमनसो भूत्वा योगाय कृतनिश्चयाः। शिशिरे यानि कर्माणि पुष्पिताश्च वनस्पतिः तैरेव चार्चनं कृत्वा जानोभ्यां पते तक्षितौ। कराभ्यां अञ्जलिं कृत्वा इमं मन्त्रमुदीरयेत्। मन्त्रः शिशिरो भवान् दातरिमं लोकनाथ हिमं दुस्तरं दुष्प्रवेशं कालं संसारान् मां तारयेमं दर्ता त्रिलोकनाथ। यस्त्वत्तैतेन मन्त्रेण शिशिरे कर्म कारयेत् सगच्चेत् परमां सिद्धिम् मम भक्त्या व्यवस्थितः। अन्यच्च ते प्रवक्ष्यामि तच्छृणुष्व वसुन्धरे मासं मार्गशिरं चैव वैशाखं च मम प्रियम्। अहं तत्र प्रवक्ष्यामि पुष्पादीनां च यत्फलम् नववर्षसहस्राणि नववर्षशतानि च। तिष्ठते विष्णो लोकेऽस्मिन् यो ददाति स्म निश्चलम् एकैकं गन्धपत्रं च दानमेतन्महत्फलम्। मतेमान् धृतेमान् भूत्वा गन्धपुष्पाणि दापयेत्। पुनरन्यत्र वक्ष्यामि गन्धपत्रस्य यत्फलम्। द्वादश्यां चैव यो दद्यात् त्रीन्मासांश्च समाहितः कौमुदस्य तु मासस्य मार्गशीर्षस्य वै तथा वैशाखस्य तु मासस्य वनमालां सुपुष्पिताम् एकचित्तं समाधाय गन्धपुष्पाणि योऽन्यसे। वर्षाणि द्वादशैवेह तेन पूजा कृता भवेत् शालपुष्पेण मिश्रेण कौमोद्यां गन्धकेन च। मासे मार्गशिरे भद्रे दद्यात् उत्फलमिश्रितम्। एवं महत्फलं भद्रे गन्धपत्रस्य च स्मृतम्। श्रुत्वेति वचनं तस्य प्रश्रयेण तु माधवी प्रहस्य प्रणयाद्वाक्यं
इत्युवाच वसुंधरा प्रभो द्वादश मासाश्च षष्ट्युत्तर शतत्रयम् तत्र द्वावेव किं मह्यं भगवान् किं प्रशंससि द्वादशीं चापि देवेश प्रशंससि सदा मम इति पृष्टस्तदा देव्या धरण्यासतो माधवः प्रहस्य तामुवाचेदम् वचनं धर्म संश्रितम् शृणौ तत्त्वेन मे देवी येने मो मम च प्रियौ तिथीनां द्वादशी चापि सर्वयज्ञ फलाधिका त्वया द्विजसहस्रेभ्यो यत्फलं प्राप्नुयान्नरः तदेकं संप्रदायैव द्वादश्यामभिविन्दति कौमुद्यां च प्रबुद्धोऽस्मि वैशाख्यां च समुद्रुतः महानाधीहरो योगस्तेनैतत्प्रभवोधरे अतः कौमुदितायां तु वैशाख्यां यतमानसः गन्धपत्रं करे गृह्य इमं मन्त्रमुदीरयेत् मन्त्रः भगवन्नाज्ञपाय इमं बहुतरं नित्यं वैशाखं चैव कार्तिकम् भगवन्नाज्ञापय इमं बहुतरं नित्यं वैशाखं चैव कार्तिकम् गृहाण गन्धपत्राणि धर्ममेव प्रवर्धय नमो नारायणेत्युक्त्वा गन्धपत्रं प्रदापयेत् पुष्पाणां च प्रवक्ष्यामि यो गुणो यच्च वैफलम् दत्त्वा वै गन्धपत्राणि पुष्पहस्त शुचिर्नरः ॐ नमो वासुदेवायेत्युक्त्वा मन्त्रमुदीरयेत् मन्त्रः भवन्नाज्ञापय सुमनां तीमाणि अर्चयितुं मां सुमनसं कुरु गृह्णेष्व सुमनस्कं देव सुगन्धेन ते नमः प्राप्नोते दधमानस्तु मम कर्म परायणः न जन्म मरणं चैव न ग्लानिं न च वैक्षुधाम् दिव्यं वर्ष सहस्रं वै मम लोकेषु तिष्ठति एकैकस्य तु पुष्पस्य पुण्यमेतन्महाफलम् सोमानो गन्धसम्भूतं यत्त्वया पूर्व प्रोच्चितम् इति श्रीवराहपुराणे सुमनो गन्धादि माहात्म्यं नाम त्रयोविंशत्यधिकशततमोऽध्यायः।